नमस्काराः सुहृदः। यः अष्टमे पाठे अस्माभिः हलादिः शेषः इति सूत्रपर्यन्तं व्याख्या विहिता आसीत्। तेन सूत्रेण भूव भूव अ इत्यत्र अभ्यासगतस्य वकारस्य लोपे कृते सति भू भूव अ इति स्थितिः जाता। इदानीम् अग्रे रूपसिद्धिः वक्तव्या। भू भूव अ इत्यस्यां स्थितौ सूत्रं प्रवर्तते ह्रस्वः। एक पदम इदं सूत्रं प्रथमैकवचनान्तम् अनेन सूत्रेण ह्रस्वो विधीयते, ह्रस्वादेशो विधीयते। कस्य उच्यते वृत्तौ अभ्यासस्य अचो ह्रस्वः स्यात्। अभ्यासस्य इति पदम् अनुवृत्त्या उपस्थितम्। अत्र लोपोऽभ्यासस्य इत्यस्मात् सूत्रात्। अचः इति पदं च परिभाषया उपस्थितं। परिभाषा वर्तते अचश्च ह्रस्व दीर्घ प्लुत शब्दैः यत्र ह्रस्व दीर्घ प्लुताः विधीयन्ते तत्र षष्ठ्यन्तम् अचः इति पदम् उपतिष्ठते। अत्र ह्रस्वः इति सूत्रे ह्रस्वः इति पदम् उच्चार्य ह्रस्वादेश विधानं कृतं वर्तते। तेन अत्र अचश्च इति परिभाषया अचः इति षष्ठ्यन्तस्य पदस्य उपस्थितिर्भवति। एवं च अर्थो जातः अभ्यासस्य अचो ह्रस्वः स्यात्। अभ्यासः वर्तते अत्र भू इति, तस्य अच वर्तते ऊकारः, स दीर्घः अस्ति। तस्य दीर्घस्य ऊकारस्य स्थाने अनेन सूत्रेण ह्रस्वादेशो विधीयते। ह्रस्वादेशे कृते रूपं जायते भू भूव अ इति। अग्रे सूत्रं वर्तते भवतेरः। पदद्वयम् इदं सूत्रम्। पदद्वयात्मकम् इदं सूत्रम्। भवतेः इति एकं पदम्, अह इति द्वितीयं पदम्। भवतेः अत्र भवति शब्दस्य षष्ठ्येकवचनं वर्तते। अत्रापि अत्र लोपोऽभ्यासस्य इति सूत्रात् अभ्यासस्य इति अनुवर्तते। तेन सह भवतेः अन्वयो भवति। अवयवावयविभाव संबंधे षष्ठी वर्तते भवतेः इत्यत्र। अतः अर्थो भविष्यति भवतेः अर्थात भू धातोः यः अभ्यासः तस्य अभ्यासस्य उः स्यात् उकारादेशः स्यात्। अह स्यात्, अह स्यात् भवतेः अह, अह स्यात् अकारादेशः स्यात्। अचः इत्यत्र षष्ठी स्थान षष्ठी वर्तते। अचः स्थाने अकारः। भवतेः इत्यत्र षष्ठी अवयवावयविभाव संबंधे वर्तते। अतः अर्थः संजातः भवतेः अर्थात भू धातोः अवयवः यः अभ्यासः तस्य अभ्यासस्य स्थाने अह अकारादेशो भवति। स च भवन् अलोन्त्यस्य इति परिभाषया अन्त्यस्य उकारस्य स्थाने भवति। भू धातोः अभ्यासः कः भू इति, तस्य अन्त्यः
वर्णः उकारः तस्य उकारस्य स्थाने अकारादेशो भवति। अतश्च वृत्तिः फलिता भवतेः अभ्यासोकारस्य अह स्यात्। कुत्र भवति अकारादेशः? लिटि। लिटि इति पदम् अनुवर्तते व्यथो लिटि इति सूत्रात्। लिटि लकारे भवति। किं भवति? भूधातोः यः अभ्यासः तस्य अभ्यासस्य अन्त्यः यः उकारः तस्य उकारस्य स्थाने अकारादेशो भवति। भवतेः इत्यस्य अर्थः भूधातु। यतोहि भवति शब्दे धातु निर्देशे स्थिप् प्रत्ययो विद्यते। एक स्थिपौ धातु निर्देशे एक प्रत्ययः स्थिप् प्रत्ययश्च धातु निर्देशे भवतः अत्र स्थिप् प्रत्ययः अस्ति। अतः भवतेः इत्यस्य अर्थो जायते भूधातोः। वक्ष्यमाण प्रयोगे प्रक्रियायां भू भूब अ इति स्थितौ भवतेरः इति सूत्रं प्रवर्तते। अनेन सूत्रेण भूधातोः यः अभ्यासः भू इति शब्दः तस्य यः अन्त्यः उकारः तस्य उकारस्य स्थाने अकारः आदेशो भवति। अकारादेशे कृते सति रूपं जातं भ भूव अ इति। एतादृश्यां स्थितौ अग्रे सूत्रं प्रवर्तिष्यते अभ्यासे चर्च। अस्मिन्नपि सूत्रे त्रीणि पदानि वर्तन्ते। अभ्यासे इति सप्तम एकवचनं, चर प्रथमैकवचनं, च इति अव्ययम्। अत्र झलां झष झषि इति सूत्रात् झलाम् इति षष्ठ्यन्तं पदं स्थानिबोधकम् अनुवर्तते। किंच च शब्देन तत्रस्थं जश् इति पदम् अपि आकृष्यते। तर्हि अस्य सूत्रस्य अर्थो भवति अभ्यासे झलां चरः स्युः जशश्च। यत्र जस् इति एकवचनान्तं वर्तते अत्र अनुवृत्तौ वचन विपरिणामेण बहुवचनान्तं कृतं। स्थानिनः सन्ति झलः, तेषां झलां स्थाने आदेशद्वयं विहितम्। एकः चरादेशः अपरश्च जशादेशः। झलां स्थाने चरः जशश्च आदेशाः भवन्ति। अत्र जिज्ञासा कर्तव्या। झलां मध्ये केषां स्थाने चरादेशः भविष्यति, केषाञ्च स्थाने जशादेशो भविष्यति। प्रथमं तावत् निर्धारयन्तु यत् अभ्यासे ये स्थानिनः सन्ति झलः ते कति सन्ति? झलः कति सन्ति? झ भ घ ढ ध, ज ब घ ढ ध, ख फ छ ठ थ, च ट त क प, श ष स ह। एते चतुर्विंशतिः झलः सन्ति। परन्तु चतुर्विंशतौ श ष स एतेषां त्रयाणां वर्णानाम् अभ्यासे स्थितिः न भवति। यतोहि हलादिः शेषः इति हलादिशेषं बाधित्वा शर्पूर्वाः खयः इति सूत्रेण वक्ष्यमाणेन शरां लोपो भवति। अभ्यासे शरां लोपो भवति। अतः तेषां स्थितिः न भवति। अतः ते तु स्थानिनो न भविष्यन्ति।
एवमेव हकारस्य स्थाने चुत्वं भवति। सूत्रं वक्ष्यति कुहोश्चुः। अनेन सूत्रेण किं भवति? अभ्यासगतस्य हकारस्य स्थाने चुत्वं च वर्गादेशो भवति। अतः स हकारोऽपि स्थानी नास्ति। एवं च चत्वारः वर्णाः स्थानिभ्यः निर्गताः। इदानीं कति वर्णाः अवशिष्टाः? 20। झ भ घ ढ ध इति पंचमवर्णाः वर्गाणां झ भ घ ढ झ भ घ ढ ध इति चतुर्थवर्णाः पंचानामपि वर्गाणां झ भ घ ढ ध इति तृतीयवर्णाः पंचानां वर्गाणां ख फ छ ठ थ इति द्वितीयवर्णाः क प च ठ त च ठ त क प इति प्रथम वर्णाः। एवं च 20 वर्णाः वर्गाणां प्रथम द्वितीय तृतीय चतुर्थाः एते स्थानिनः अवशिष्टाः। एतेषां वर्णानां स्थाने चरादेशोऽपि विधेयः जशादेशोऽपि विधेयः। तर्हि केषां स्थाने चरादेशः केषां वा स्थाने जशादेशः इत्याकांक्षायां स्वयं ग्रंथकारैः उच्यते झषां जशः खयां चरः। ये अभ्यासे स्थानिनः अवशिष्टाः ते सन्ति 20। झय पदवाच्याः झय प्रत्याहार बुद्ध्याः 20 वर्णाः। तत्र झ भ घ ढ ध ज ब ग ढ ध इति झष पदवाच्याः 10 वर्णाः सन्ति स्थानिनः। 10 सन्ति झषः। तेषां झषां स्थाने जशः आदेशाः भवन्ति। अर्थात वर्ग तृतीयानां वर्ग चतुर्थानां च वर्णानां स्थाने वर्ग तृतीयाः जशः आदेशाः भवन्ति। अंतरतम्यात् स्थानकृतात् यद वर्गस्य स्थानी तद वर्गस्यैव आदेशः भवति। यथा झकारस्य जकारस्य च स्थाने जकारः, गकारस्य घकारस्य च स्थाने गकारः, डकारस्य ढकारस्य च स्थाने डकारः, दकारस्य धकारस्य च स्थाने दकारः, बकारस्य भकारस्य च स्थाने बकारः। एवं रूपेण झषां स्थाने जशः आदेशाः भवन्ति। झषां स्थाने जशः कुतः? झषां स्थाने चरः कुतो न भवन्ति? प्रश्नः अस्ति। झषां स्थाने जशः एव कुतो भवन्ति? झषां स्थाने चरः कुतो न भवन्ति? स्थानं तु तस्य तस्य वर्गस्य तत्तत् एकैकं स्थानं वर्तते। किम् आन्तरतम्यं? केन आन्तरतम्यं? बाह्य प्रयत्न कृतात् आन्तरतम्यात् झषां के प्रयत्नाः सन्ति? झषां प्रयत्नाः के सन्ति? झषां प्रयत्नाः संभाराः नादाः घोषाश्च। हषः संभाराः नादाः घोषाश्च। संभारनाद घोष प्रयत्नवन्तः सन्ति झषः। अतः तेषां स्थाने तत्प्रयत्नवन्तः एव जशः आदेशाः स्युः। एवमेव खयां स्थाने भवति चर आदेशः। खयः सन्ति ख फ छ ठ थ इति द्वितीयाः, च ट त क प इति प्रथम वर्णाः।
एतेषां स्थाने अत्रापि बाह्य प्रयत्नकृत साम्यात् चरः आदेशाः भवन्ति। यतो हि खयां प्रयत्नाः के सन्ति, खयां प्रयत्नाः के सन्ति, खरो विवाराः श्वासाः अघोषाश्च। विवार श्वासा घोष प्रयत्नवन्तः सन्ति खरः, अतः तेषां खरां तत्र खर मध्ये श श स एते वर्णाः तु अत्र स्थानिनः न सन्ति इति उक्तमेव। तर्हि खय वर्णाः अवशिष्टाः, खयां प्रयत्नाः सन्ति विवारः श्वासः अघोषाः, अतः तेषां स्थाने तत्प्रयत्नवन्तः एव चरः आदेशाः भवन्ति आन्तरतम्यात्। एकम् आन्तरतम्यं बाह्य प्रयत्न कृतं तेन तृतीय चतुर्थानां वर्णानां स्थाने तृतीय वर्णाः आदेशाः भवन्ति। किंच प्रथम द्वितीय तृतीय वर्णानां स्थाने तृतीय वर्णाः आदेशाः भवन्ति बाह्य प्रयत्न कृत साम्यात्। स्थान कृत साम्यात् स्थान कृतात् आन्तरतम्यात् तद वर्गस्य स्थाने तद वर्गीयः एव आदेशः भवति। यद वर्गीयः स्थाने तद वर्गीयः एव आदेशः। कस्मात् कारणात् स्थान कृतात् आन्तर्यात्। क ख अनयोः स्थाने ककारः, यतो हि तयोः ककारेण सह स्थान कृतम् आन्तर्यम्। च छ अनयोः स्थाने चकारः, ज ट ठ अनयोः स्थाने टकारः, त थ अनयोः स्थाने तकारः, प फ अनयोः स्थाने पकारः। एवं स्थान कृतात् आन्तर्यात् तत्तद् वर्गीयाः एव आदेशाः भवन्ति। एवमेव झषां झषः इत्यत्रापि ग घ अनयोः स्थाने गकारः, ज झ अनयोः स्थाने जकारः, ड ढ अनयोः स्थाने डकारः, ब भ द थ अनयोः स्थाने दकारः, ब भ अनयोः स्थाने बकारः। एवं क्रमेण आदेशाः भवन्ति। अत्र प्रयत्न प्रयत्न साम्यम अपि अपेक्षितम्, स्थान साम्यम अपि अपेक्षितम्, उभयम् आन्तर्यम् अपेक्षितम्। बाह्य कृत बाह्य प्रयत्न कृतात् आन्तरतम्यात् भवति। किं भवति? झषां स्थाने झषः आदेशाः भवन्ति, खयां स्थाने चरः आदेशाः भवन्ति। किंच स्थान कृतात् आन्तरतम्यात् यद वर्गीयाः झषः तेषां स्थाने तद वर्गीयाः एव झषः, किंच यद वर्गीयाः खयः तेषां स्थाने तद वर्गीयाः एव चरः आदेशाः भवन्ति इति स्वयं ग्रंथकारेण स्पष्टं प्रतिपादितं। झषां झषः खयां चरः। तत्रापि प्रकृतिजषां प्रकृतिजषः प्रकृतिचरां प्रकृतिचरः इति विवेकः। झषां वर्णानां मध्ये जषः अपि सन्ति, स्थानिनः जषः अपि सन्ति, आदेशः अपि जष वर्तते। तत्र यदि स्थानी जस अस्ति तर्हि तस्य स्थाने स्वभावतः आदेशोपि जष एव भविष्यति। यदि स्थानी चर वर्तते तर्हि तस्य स्थाने आदेशोपि चर एव भविष्यति इति उक्तं। प्रकृतिजषां प्रकृतिजसः प्रकृत्या स्वभावेन स्थानिनः ये जषः तेषां स्थाने स्थानिनः आदेशाः अपि जषः एव भवन्ति। एवं प्रकृतिचरां प्रकृत्या स्वभावेन स्थानिनः यदि चरः सन्ति तर्हि तेषां स्थाने आदेशः अपि चरः एव भवन्ति इति विवेकः। कस्मात्? तत्र हेतुः उक्तः आन्तरतम्यात्। द्विविधम् आन्तरतम्यं पूर्वं निरूपितं। बाह्य प्रयत्न कृतेन आन्तरतम्येन झषां झषः खयां चरः, किंच स्थान कृतेन आन्तरतम्येन तत्तद् वर्गीयस्य स्थानिनः तत्तद् वर्गीयः एव आदेशः इति स्पष्टं संजातं।
अस्य सूत्रस्य व्याख्यानम् इति मन्ये। काचित् अस्पष्टता तु नास्ति। तर्हि अनेन सूत्रेण भ भूव अ इत्यत्र अभ्यासः यः भ इति शब्दः तत्र यः भकारः स भकारः वर्तते झष् वर्ग चतुर्थः तस्य स्थाने आदेशो भविष्यति झष् वर्ग तृतीयः बकारस्य स्थाने बकारः। यदि बकारोपि स्यात् स्थाने तर्हि तस्यापि स्थाने बकार एव स्यात्। पर्जन्यबल लक्षण प्रवृत्ति भवति। तो अत्र अभ्यासे चर्चा इति सूत्रेण अभ्यासे भकारस्य स्थाने जस्त्वे जकारादेशे कृते सति रूपं संजातं ब भूव अ इति रूपं वर्तते। वर्ण सम्मेलने कृते तु बभूव इति रूपं सिद्धं भवति, परन्तु अत्र बुद्धि वैषद्याय अन्यत् अपि व्याख्यानं ग्रंथकृद्भिः प्रस्तूयते। असिद्धवदत्राभात् इदं सूत्रं वर्तते षष्ठाध्याये चतुर्थपादे 22तमम् इदं सूत्रम्। अस्मिन् सूत्रे कानि पदानि सन्ति? असिद्धवत् वति प्रत्ययान्तम् अव्ययम् अत्र सप्तम्यर्थे त्रल प्रत्ययान्तम् अव्ययम् आ निपातः अव्ययम् भात भ शब्दात् पंचम्येक वचनम् भात भसंज्ञा वर्तते यचिभम् इति सूत्रेण भसंज्ञा विधीयते। तस्मात् भ शब्दात् पंचम्येक वचने रूपं वर्तते भात। आंग योगे तत्र पंचमी वर्तते। आंग मर्यादा वचने अनेन सूत्रेण मर्यादायाम अर्थे अभिविधौ च अर्थे तत्र वचन शब्देन अभिविधिः गृहीता। आंग मर्यादा वचने इति सूत्रेण मर्यादायाम वचन सामर्थ्यात् अभिविधौ च अर्थे किं भवति? आंग इत्यस्य कर्म प्रवचनीय संज्ञा भवति। तद योगे पंचमी भवति। पंचम्यपांग परिभिः कर्म प्रवचनीय संज्ञकैः अप आंग परि इत्येतैः योगे पंचमी विभक्तिर्भवति। आमुक्तेः संसारः आ बालेभ्यो हरिभक्तिः। अत्र प्रथमे उदाहरणे आ मुक्तेः संसारः। अत्र मुक्ति शब्दात् पंचमी वर्तते कर्म प्रवचनीय संज्ञक आंग शब्देन योगे। अत्र आंग शब्दस्य कः अर्थः? मर्यादा। आ मुक्तेः संसारः अर्थात संसारः भवति, संसारः वर्तते किं काल पर्यन्तम्? मुक्ति काल पर्यन्तम् अर्थात मुक्तेः प्राक्। मुक्तेः प्राक् भवति संसारः, न तु मुक्तौ संसारः। मुक्ति अवस्थायां संसारो न भवति। संसार बंधनान् निवृत्तिरेव मुक्तिः। मुक्तौ संसारो न भवति, मुक्तेः प्राक् संसारो भवति। यावत् मुक्तिर् न लभ्यते तावत् पर्यन्तं संसारः अस्ति। आ मुक्तेः संसारः अत्र आंग मर्यादावाचकः अस्ति। तस्य कर्म प्रवचनीय संज्ञायां तद योगे मुक्ति शब्दात् पंचमी अस्ति।
आ मुक्ते आ बालेभ्यो हरिभक्ति हरिभक्ति कुत्र वर्तते आ बालेभ्यः बालान् अपि सर्वान् अभिव्याप्य अत्र आंग अभिविधौ वर्तते बालेभ्यः प्राक् हरिभक्ति इति न अपितु बालान् अभिव्याप्य हरिभक्ति हरिभक्ताः बालाः अपि भवन्ति युवानोऽपि भवन्ति वृद्धाः अपि भवन्ति पुरुषाः अपि भवन्ति स्त्रियः अपि भवन्ति बहूनि उदाहरणानि सन्ति पुराणेषु बालानां हरिभक्तेः भक्त प्रह्लादादीनां ध्रुवादीनां बहूनि उदाहरणानि सन्ति आ बालेभ्यः हरिभक्ति मने बालान् अभिव्याप्य हरिभक्तिरस्ति बालेष्वपि अस्ति बालान् विहाय अस्ति इति न अत्र अभिविधौ वर्तते आंग तस्यापि कर्म प्रवचनीय संज्ञा तद योगे बालेभ्यः इत्यत्र पंचमी विभक्तिर्विहिता तथैव अत्र यह आंग सह अभिविधौ अर्थे वर्तते ध्यानेन अस्य सूत्रस्य अर्थः अवगन्तव्यः अन्यथा अर्थ अवगमे क्लेशः स्यात् आ भात इत्यत्र यह आंग सह अभिविधौ अर्थे वर्तते तस्य कर्म प्रवचनीय संज्ञा अस्ति अतएव तद योगे भ शब्दात् पंचमी विभक्ति विहिता पंचम्यपां परिभिः इति सूत्रेण तो भात आ अर्थात भम अभिव्याप्य भ शब्देन भाधिकारो गृहीतव्यः षष्ठाध्यायस्य चतुर्थे पादे भस्य इति सूत्रस्य अधिकारो वर्तते किं पर्यन्तम पाद समाप्ति पर्यन्तम आचार्यैः तथा व्याख्यातत्वात् भस्य इत्यस्य अधिकारः पाद समाप्ति पर्यन्तम वर्तते तम भाधिकारम अभिव्याप्य इति अर्थः संजातः आ भात अनयोः पदयोः आ भात अर्थात भाधिकारम अभिव्याप्य यावत् पर्यन्तं भस्य इति सूत्रस्य अधिकारो वर्तते तावत् पर्यन्तं किं पर्यन्तं भस्य इत्यस्य अधिकारो वर्तते पाद समाप्ति पर्यन्तं वर्तते अतः आभात इत्यस्य कः अर्थः जातः पाद समाप्ति पर्यन्तं तदेव उक्तं वृत्तौ आपाद परिसमाप्ते आपाद परिसमाप्ते अयम् अर्थः आभात अनयोः पदयोः कथम अयम् अर्थः जातः इति निरूपितः किम आरभ्य पाद समाप्ति पर्यन्तम तो समाप्ति ही समाप्ते अवधि ही तो उक्तः किंतु आरंभस्य अवधि अपि वक्तव्यः किम आरभ्य पाद समाप्ति पर्यन्तम इति जिज्ञासा वर्तते तत्र अनेन सूत्रेण उच्यते असिद्ध पदत्राभात् इत्यनेन उच्यते पाद समाप्ति पर्यन्तम तो उपस्थितत्वात् इदं सूत्रम एव पूर्वावधि अस्मात् सूत्रात् अग्रे इतः अस्मात् सूत्रात् अग्रे पाद समाप्ति पर्यन्तम अतः अर्थो जाता इतो ऊर्ध्वम् किम आरभ्य इत्याकांक्षायाम् उपस्थितत्वात् इदम् एव सूत्रम् पूर्वावधि रूपेण ग्रहीतव्यम् अतः अर्थो संजातः अर्थः संजातः इतः ऊर्ध्वम् अस्मात् सूत्रात् उपरि
अर्थात स्नान न लोपः इत्यारभ्य। अस्मात् सूत्रात् उपरि सूत्रम् अस्ति स्नान न लोपः। स्नान न लोपः इति सूत्रम् आरभ्य षष्ठाध्यायस्य चतुर्थपादस्य समाप्ति पर्यन्तम् अयम् अर्थः संजातः। विहितं कार्यम् इति अध्याहरणीयम्। अध्याहारो विधेयः विहितं कार्यम् अनयोः पदयोः। अस्मात् सूत्रात् अग्रे पाद समाप्ति पर्यन्तं विहितं यत् कार्यम् तत् कार्यम् आभीयम्। तत् किं भवति? आभीयं कार्यं किं भवति? उच्यते असिद्धवत्। असिद्धवद् भवति। आभीयं कार्यम् असिद्धवद् भवति।